ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरोतोयनिधीवगाह्य स्थितः पृथिव्या इव मानदण्डः अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः। अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। एकः हि दोषः गुणसन्निपाते निमज्जति इन्दोः किरणेषु इव अंकः। न जातम् न जातम्। किं किं न जातम्? हिमं सौभाग्यविलोपि न जातम्। कस्य? यस्य अनन्तरत्नप्रभवस्य यस्य हिमं सौभाग्यविलोपि न जातम्। निमज्जति कः निमज्जति? दोषः निमज्जति। कस्मिन्? गुणसन्निपाते दोषः एकः दोषः निमज्जति। कः इव? अंकः इव। केषु? किरणेषु। कस्य? इन्दोः। इन्दोः किरणेषु अंकः इव एकः दोषः गुणसन्निपाते निमज्जति। तर्हि अनन्तरत्नप्रभवस्य यस्य हिमं सौभाग्यविलोपि न जातम् हि एकः अपि दोषः गुणसन्निपाते इन्दोः किरणेषु अंकः इव निमज्जति। अनन्तरत्नप्रभवस्य यस्य हिमं सौभाग्यविलोपि न जातम् हि एकः अपि दोषः गुणसन्निपाते इन्दोः किरणेषु अंकः इव निमज्जति। तत्र किमुच्यते? अनन्तरत्नप्रभवस्य नाम स्थानम्। अनन्तानां रत्नानाम् इदं प्रभवः नाम कारणम्। हिमालये अनन्तरत्नानि वर्तन्ते, रत्नानाम् आकरः अस्ति इति। तर्हि तादृशस्य हिमवतः यद्धिमम् अस्ति नाम तत्र किं भवति? तत्सर्वमपि हिमेन पूरितं खलु, आच्छादितं भवति। वस्तुगत्या यदि तेन आच्छादितं न स्यात् चेत् तत् रत्नानि सम्यक् दृश्यन्ते खलु इत्यभिप्रायः। सम्यक् दृश्यन्ते चेत् इतोपि द्रष्टुं सम्यक् भवति। तथापि इदं यद्धिमम् अस्ति तत् तस्य सौभाग्यविलोपि, सौभाग्य नाम सौन्दर्यं, सौन्दर्यकारणं, सौन्दर्यस्य लोपकारणं न अभवत्। तर्हि अत्र गुणः नाम कः? गुणः नाम समीचीनः अंशः कः? रत्नानि। दोषः हिमं। तर्हि अयं दोषः तत्र सौन्दर्यस्य नाशकं न अभवत्। यथा वा एकः अपि दोषः गुणसन्निपाते सति न निमज्जति। इदं लोकेपि किमिति? एकः यः दोषः गुणानां सन्निपाते नाम बहूनां गुणानां संयोगे, सन्निपाते नाम संयोगे समभिव्याहारे सति एकः यः दोषः, समभिव्याहारः नाम तत्तेन परिच्छादितः, तत्परितः गुणाः भवन्ति। एकः क्वचित् दोषः मध्ये भवति चेदपि सः न तथा ज्ञायते। कथं? यथा चन्द्रस्य वस्तुगत्या कलङ्कं विद्यते, तत्र अंकम् इति यदुच्यते तदेव कलङ्कम्। अंकं नाम किं? तत्र किं कृष्णवर्णेन तत्र शशाङ्कः इत्यादिकम् उच्यते खलु। तद्भवति चेदपि इन्दोः किरणेषु, चन्द्रस्य किरणेषु यथा वा तदपि निमज्जति, तथा सम्यक् न दृश्यते अयं दोषः अस्ति इति तद्वत्। किन्तु अत्र अन्यदपि अस्ति यत् क्वचित् दोषः अस्ति चेदेव गुणस्य प्राशस्त्यं ज्ञायते इति। यदि सर्वांशे दोषरहितमेव स्यात् तर्हि तत् वस्तुगत्या द्रष्टुं सम्यक् न स्यात्।
उच्यते खलु in order to know the greatness of pleasure you need to know the reality of pain. If you don't know the darkness you don't know the significance of light. एवं खलु. So if there is everything it is white, if there is no black, then there is nothing to see, there is nothing beauty. Right? तद्वदेव अत्रापि उच्यते इत्यभिप्रायः. नाम अनेन किं द्विधमपि उक्तमस्ति. यत् तत्र अनन्तरत्नानि विद्यन्ते परं तत्र हिमोपि विद्यते इत्यपि अनेन ज्ञायते. अनन्तरत्न प्रभवस्य अकारान्त पुंलिंग अनन्तरत्न प्रभव शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं. यस्य दकारान्त पुंलिंग यत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं. हिमं अकारान्त नपुंसकलिंग हिम शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. न अव्ययम्. सौभाग्यविलोपी इकारान्त नपुंसकलिंग सौभाग्यविलोपी शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपं. जातं तावदेव नपुंसकलिंग प्रथमा विभक्ति. अकारान्त नपुंसकलिंग जात शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. एकः अकारान्त संख्यावाचक एक शब्दस्य पुंलिंगः अकारान्त पुंलिंग संख्यावाचक एक शब्दस्य नित्य एकवचनः नित्य एकवचन रूपं. प्रथमा विभक्ति. प्रथमा विभक्ति नित्य एकवचनान्तं रूपं. हि अव्ययं. दोषः अकारान्त पुंलिंग दोष शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपं. गुणसन्निपातः अकारान्त पुंलिंग गुणसन्निपात शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं. निमज्जति इति क्रिया. किमिति मज्ज धातुः. नि उपसर्गपूर्वक मज्ज धातोः कर्तरि लटि प्रथमा पुरुष एकवचनान्तं रूपं. इन्दोः उकारान्त पुंलिंग इंदु शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं. किरणेषु अकारान्त नपुंसकलिंग पुंलिंगः किरणः. अकारान्त पुंलिंग किरण शब्दस्य षष्ठी विभक्ति सप्तमी विभक्ति बहुवचनान्तं रूपं. इव अव्ययम्. अंकः अकारान्त पुंलिंग अंक शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम्. अनन्तरत्न प्रभवस्य अनन्तानि च तानि रत्नानि अनन्तरत्नानि अनन्तरत्नानां प्रभवः प्रभवः तस्य सौभाग्यस्य विलोपी. गुणसन्निपाते गुणानां सन्निपातः गुणसन्निपातः तस्मिन् गुणसन्निपाते. श्लोकं वदतु. अनन्तरत्न प्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम् एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः. यश्चाप्सरो विभ्रममण्डनानां सम्पादयित्रीं शिखरैर्बिभर्ति. यश्चाप्सरो विभ्रममण्डनानां सम्पादयित्रीं शिखरैर्बिभर्ति. यश्चाप्सरो विभ्रममण्डनानां सम्पादयित्रीं शिखरैर्बिभर्ति. वलाहकच्छेदविभक्तिरागाम् अकालसन्ध्यामिव धातुमत्ताम्. वलाहकच्छेदविभक्तरागाम् अकालसन्ध्यामिव धातुमत्ताम्. वलाहकच्छेदविभक्तरागाम् अकालसन्ध्यामिव धातुमत्ताम्. यः च अप्सरो विभ्रममण्डनानां सम्पादयित्रीं शिखरैः बिभर्ति. वलाहकच्छेदविभक्तरागाम् अकालसन्ध्याम् इव धातुमत्ताम्. धातुमत्तां बिभर्ति.
धातु भवतु भवतु बिभर्ति काम बिभर्ति धातुमत्तां बिभर्ति किमिव कामिव बिभर्ति बलाहकच्छेद अकाल धातुमत्ताम् इत्यस्य बलाहकच्छेद विभक्तरागाम् इति विशेषः कामिव अकालसन्ध्यामिव धातुमत्तां बिभर्ति धातुमत्ता कथं भूता बलाहकच्छेद विभक्तरागां धातुमत्तां बिभर्ति पुनः कथं भूताम् सम्पादयित्रीं धातुमत्तां बिभर्ति केषां सम्पादयित्रीम् अप्सरो विभ्रम मण्डनानां सम्पादयित्रीं धातुमत्तां बिभर्ति अन्ततो गत्वा यः च अप्सरो विभ्रममण्ड किं यः च अथवा यः किञ्च इति किञ्च इत्यस्मिन् अर्थे चकारः किञ्च इत्यस्मिन् अर्थे किञ्च यः अप्सरो विभ्रममण्डनानां सम्पादयित्रीं बलाहकच्छेदविभक्तरागां धातुमत्ताम् अकालसन्ध्यामिव कैः बिभर्ति शिखरैः बिभर्ति तर्हि किञ्च तावदेव न किन्तु इतोपि यः नाम यः हिमवत्पर्वतः अप्सरो विभ्रममण्डनानां सम्पादयित्रीं न अप्सरसः वर्तन्ते तेषां विभ्रमः नाम अलङ्कारः अथवा विभ्रमः इत्यनेन मण्डनं नाम अलङ्कारः विभ्रममण्डनं नाम तेषां विपरीत नाम विचित्र अलङ्काराणां सम्पादयित्री भवति धातुमत्ता यत् हिमवतः धातुमत्व नाम हिमवत्पर्वते तत्र अनेके तत्र समीचीनाः धातवः नाम किं गैरिकाचूर्णम् इत्यादिकम् उच्यते नाम यत् विच आर् कन्सिडर्ड टू बी एक्सोटिक अप्सरसः किं कुर्वन्ति दे विल यूज एक्सोटिक मटीरियल्स फॉर देयर किं ब्यूटी तर्हि तत्सर्वमपि कुतः स्वीकुर्वन्ति ते हिमवत्पर्वतात् स्वीकुर्वन्ति so all their beauty products are made by are available with himavatparvata himalayas तर्हि अप्सरो विभ्रममण्डनानां सम्पादयित्री इयं धातुमत्ता धातुमत्वं नाम धातुसत्त्वं धातः नाम किं तत्र गैरिकादि किं सिन्दूरगैरिकादि किम् औषधीनां तत्र विद्यमानत्वं धातुमत्वम् इदं सर्वमपि अप्सरसां यत् अलङ्कारमस्ति विभ्रमालङ्कारमस्ति विचित्रालङ्काराणि तेषां सम्पादकं भवति तावदेव न किन्तु वलाहकच्छेदविभक्तरागाम् अनन्तरं तत् कथम् अनन्तरम् अनेन किमुच्यते हिमवत्पर्वताः तत्र अत्यन्तम् उन्नते भवन्ति खलु तर्हि तत्र वलाहकः नाम किं वलाहकः नाम मेघः मेघानां छेदेषु विभक्तरागा इयं धातुमत्ता नाम एतेषां धातूनां समीचीनः प्रकाशः भवति अयमपि प्रकाशः मेघानां छिद्रेषु ज्ञायमानः यतः अत्यन्तम् उन्नते भवन्ति तावदुन्नते मेघाः अपि भवन्ति मध्ये तर्हि मेघाः भवन्ति चेत् आवृतत्वात् ते नैव दृश्येरन् किन्तु दृश्यन्ते कथं मेघानां छिद्रेषु एतेषां प्रकाशः सम्यक् बहिर्ज्ञायते तर्हि बलाहकच्छेदेषु विभक्तः रागः नाम वर्णः सा अस्ति तद्वदस्ति सा धातुमत्ता कथमस्ति द्रष्टुम् इति चेत् अकालसन्ध्यामिव अकालसन्ध्या सन्ध्याकाले तावत् ऑरेंज कलर मध्ये भवति किन्तु तत्र तु सर्वदा सन्ध्याकाले यः वर्णः सः वर्णः तत्र दृश्यते तर्हि सा अकालसन्ध्या सन्ध्याकालभिन्नेऽपि काले सन्ध्यावर्णः तत्र दृश्यते नाम सन्ध्यावर्णप्रकाशः
तेभ्यः धातुभ्यः आगच्छति इत्यभिप्रायः। तादृशधातवः तत्र सन्ति। That means they are illuminous. They're luminous. वलाहकच्छेद विभक्तरागां धातुमत्तां बिभर्ति हिमव यः बिभर्ति यः कुत्र बिभर्ति शिखरैः बिभर्ति शिखरेषु हिमवत्पर्वतशिखरेषु तत्र एतादृशधातवः भवन्ति इति कृत्वा सा अकालसन्ध्या इव भाति। यः दकारान्त पुंलिंग यत् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं च अव्ययम् अप्सरो विभ्रम मंडनम अकारान्त नपुंसकलिंग अप्सर विभ्रम मंडन शब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपं संपादयित्रीं ऋकारान्त स्त्रीलिंग ईकारान्त स्त्रीलिंग संपादयित्री शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं शिखरैः अकारान्त पुंलिंग शिखर शब्दस्य तृतीया विभक्ति बहुवचनान्तं रूपं बिभर्ति डुभ्रुञ् भरणे इति धातुः डुभ्रुञ् भरणे बिभर्ति बिभृतः बिभ्रति डुभ्रुञ् भरणे धातोः लटि प्रथमा पुरुष एकवचनान्तं रूपं बलाह कच्छेद विभक्त रागाम आकारान्त स्त्रीलिंग बलाह कच्छेद विभक्त रागा शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं अकाल संध्याम् आकारान्त स्त्रीलिंग अकाल संध्या शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् इव अव्ययम् धातुमत्ताम् आकारान्त स्त्रीलिंग धातुमत्ता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम्। अप्सरो विभ्रममण्डनानाम् अप्सरसां विभ्रमाणि अप्सरो विभ्रमाणि तेषां मण्डनम् अप्सरो विभ्रममण्डनं तेषां वलाहकच्छेद विभक्तरागां वलाहकस्य छेदः वलाहकच्छेदः वलाहकच्छेदेषु विभक्तः रागः येन येषां वा यया वा यया वलाहकच्छेद विभक्तरागा तां वलाहकच्छेद विभक्तरागा अकाले संध्या अकाल संध्या तां धातुमत्तां धातोः इदं नाम धातो वत्वं मतप्रत्ययः। यश्चाप्सरो विभ्रममण्डनानां सम्पादयित्रीं शिखरैर्बिभर्ति वलाहकच्छेद विभक्तरागाम् अकाल संध्याम् इव धातुमत्ताम्।